सर्वगन्धानां तामिहोपवहे श्रियम् गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते पुनः शुद्धोदकस्नानम् आचमनीयं जलं समर्पयामि। ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। सुगन्धितद्रव्येण स्नापयामि। श्री भवानी शंकराभ्यां नमः। श्री पार्थिवेश्वराय नमः। ओम शुद्धवालः सर्वशुद्धवालो मणिवालस्ताश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाज्याम अवलिप्ता रौद्रा नभोरूपाः पार्जन्याः। शुद्धोदकस्नानं समर्पयामि। भगवता श्री पार्थिवेश्वराय नमः। स्नानान्ते पुनराचमनीयं जलं समर्पयामि। ॐ महौ सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। उत्तरे निर्माल्यं विसृज्य पुनः गन्धाक्षतपुष्पैः समर्भ्यर्च्य बिल्वपत्रैराच्छाद्य महाभिषेकम्। ओम भुव ओम स्वः। ओम मा नमस्ते रुद्रमन्य भवतु ते खवे नमः। बाहुभ्यामुत ते नमः। जाते रुद्रशिवा तनुरघोरा पापकासने तया नस्तन्वा शन्तमया गिरिशन्ता विचाकसेः गिरसन्तास्ते विवर्गस्थवे शिवाङ्गिरतृताङ्कुर्माहि गुंसे हे पुरुखं जगतो शिवेन वचसा त्वा गिरिसाच्छा वदामसे यथा नः सर्वमे जगदेक्ष्मगुं सुमना असता अद्यवो च तद्विता प्रथमो कहीं च सर्वाञ्जं वयं सर्वा च जातु धान्यो धराचेहि परा सुवासो जस्ताम्रो अरुणत बभ्रोः सुमङ्गलः जय चेन गों रुद्रावितो दीक्षश्रुताः सहस्रसौ वैखा गुंहेरै महे असोजो वस्त्रपतिनील उतैनं गोपा अदृशन् उदहारजः सदृशो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मे दुःखे अथो जेयसत्वानौ हन्तेभ्यो करन् नमः प्रमञ्च धन्वनस्तमवयो राज्ञोर्जाम्मा जासते पराता भगवो वपा बीजं ननोः कपर्दिनो विशल्यो बाणवाङ्गुत अनेसन्नस जायखभ आभुरसनिखङ्गदेहे जाते हेतेर्मेरुषमहस्ते बभूवते धनोः तयास्मान् परिते धन्वनो हेतिरस्मान् वृणतो विश्वतः अथो जयगुदिस्तवारे अस्मन्निदेहितं मा अवतते धनुष्टुगं सहस्राक्षसते खुदेन शीर्षल्यानामुखा शिवो नः नमस्तायुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महन्तमुतमानो अर्वकं मानो क्षन्तमुतमानो क्षितं मानो वदेहे पितरं मोतमातरं मानः रुद्ररेरिकः मानस्तोकेतनये मान आयुक्ष्यमानो गोखमानो अश्वैखुरेरिकः मानो वीरानद्रभामिनो वधेरः विगमन्तः सदमित्वा नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामुतः श्री भवानी शंकराभ्यां नमः। महाभिषेकस्नानं समर्पयामि।